ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते नामधातुप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 12 पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे तत्र आदौ श्वन् शब्दविषये यः विचारः आरब्धः आसीत्, श्वानम् आचष्टे शावयति। तत्रैव मतभेदेन अस्माभिः विमर्शः कृतः। नाम केषाञ्चन मते शृणयति इत्यपि रूपं भवति। तत्र उक्तं यत् अन्ये तु नस्तद्धिते इति न इह अतिदिश्यते इष्ठनितस्य अदृष्टत्वात्। ब्रह्मिष्ठ इत्यादौ परत्वात् टेः इत्यस्यैव प्रवृत्तेः तेन शृणयति इति रूपम् आहुः इति उक्तवान् ग्रन्थकारः। नाम अन्येषां मते इदम्, अस्य मते तु शावयति इति यत्पूर्वं साधितं तदेव भवति इति उक्तं व्याख्यादिषु। ततः विभिन्नानि मतानि पुरस्कृत्य विद्वांसम् आचष्टे इत्यत्रापि तद्वदेव विमर्शः कृतः। विद्वांसमाचष्टे विद्वयति तत्र उक्तम् अङ्गवृत्तपरिभाषया सम्प्रसारणं न इत्येकेन इति केचन कथयन्ति। सम्प्रसारणे वृद्धौ आवादेशे च विदावयति इत्यन्ये इति अन्येषां मतम्। नित्यत्वात् तिलोपात् प्राक् सम्प्रसारणम्, अन्तरङ्गत्वात् पूर्वं तिलोपः, विदयति इत्यपरे इति पठितम्। मतभेदेन तत्र विद्वयति अपि च विदावयति, विदयति इमानि रूपाणि दृष्टानि। ततः उदञ्चम् आचष्टे उदीचयति इति उदीचि इति ण्यन्तान्नामधातोः रूपाणि उक्तानि। अस्य लुङि तु उदयीचिचत् इति पठितं। तदेव उपसर्गसमानाकारकं पदं पृथक् क्रियते इति नियमानुसारं। ततः प्रत्यञ्चम् आचष्टे इत्येतस्मिन् अर्थे प्रतीचयति इति रूपं पठितं। ततः लुङि प्रत्यचिचत् इति अत्र पठितं। ततः प्रकृते इको सवर्णे शाकल्यस्य ह्रस्वश्च इति पाक्षिकः प्रकृतिभावः अपि भवति। अतः पक्षे प्रति अचिचत् इत्यादीनि रूपाणि अपि भवन्ति इत्युक्तम्। इति एतावत् पर्यन्तं वयं गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। तत्र प्रतीचयति इति अच इत्यल्लोपे चौ इति पूर्वस्य दीर्घः प्रत्यचिच्छदिति इह अचः इत्यल्लोपे चिशब्दात् प्राक् अटि तकारात् इकारस्य यण् अचः इत्यकारलोपस्य आभियत्वेपि असमानाश्रयत्वान्नासिद्धत्वं लोपस्य णिनिमित्तत्वात् आटस्तु लुङ्निमित्तत्वात् इको सवर्णे इति न समासे इति तु न पृथक्करणेन समासनिवृत्तेः इति। नाम
इको सवर्णशाकलस्य ह्रस्वस्य इत्यत्रैव न समासे इति यद्वार्तिकं पठितं तस्य तु अत्र प्रवृत्तिः न भवति इति। अतः पाक्षिकः प्रकृतिभावः अत्र प्रवर्तते एव इति एतावत्पर्यन्तं वयं गते पाठे पठितवन्तः। अयम् अस्मत्क्रमे तिङन्ते नामधातुप्रकरणस्य अस्य 22तमः पाठः प्रवृत्तः अभूत्। अधुना अस्माकं क्रमे अस्य नामधातुप्रकरणस्य तत्र अग्रिमः 23तमः पाठः आरब्धः भवति। 23 अस्य पाठस्य आरम्भः अस्माभिः समीचयति इति क्रियापदं पुरस्कृत्य करिष्यते। तस्य निर्माणप्रक्रियां नाम विग्रहं सूचयति। मूले कथयति सम्यञ्चम् आचष्टे समीचयति। अयं प्रयोगः अपि शब्दाधिकारे सम्यञ्च सम्यक् सम्यञ्चौ सम्यञ्चः इत्यादीनि रूपाणि तत्र अस्माभिः विस्तरेण पठितानि। सम्यक् इति अव्ययमपि भवति, तत्तु पृथक्। तत्र सम्यक् इति न भवति, प्रायः सम्यङ् इति भवति। भवतु तर्हि सम्यञ्चम् आचष्टे इत्येतस्मिन् अर्थे प्रातिपदिकात् धात्वर्थे बहुलमिष्ठवच्च इत्यनेन णिच् भवति। सम उपसर्गपूर्वकात् अञ्च इति धातुः। एवं खलु, न लोपः भवति। सम् अच् इ एवं खलु। व्याख्याता कथयति समः समी इति सम्यादेशः इति। तथापि अस्ति। समः समी इत्यनेन सूत्रेण सम् इत्येतस्य स्थाने समी इति आदेशो भवति। समी अच् इ इति जायते। कथयति अचः इति लोपे चौ इति दीर्घः, नाम समी अच् इ इत्यवस्थायाम् अचः अकारस्य लोपः भवति। अतः समी च इ इति जायते। अतः किमुक्तं? चौ इति दीर्घः, चौ इत्यनेन सूत्रेण दीर्घः अत्र भवति। अतः समी च इ समीचि इति अत्र नामधातुः सिद्धो भवति। अस्य समीचि इति नामधातोः रूपाणि आदौ वदामः। मूले पूर्ववत् लुङि विशेषः उच्यमानः अस्ति। तर्हि लुङि तं विशेषं पठित्वा लुङि अपि रूपाणि वदिष्यामः। आदौ तावत् लटः आरभ्य तत्र आशीर्लिङ्गं यावत् रूपाणि वदामः। तत्र लटि परस्मैपदपक्षे समीचयति समीचयतः समीचयन्ति समीचयसि समीचयथः समीचयथ समीचयामि समीचयावः समीचयामः आत्मनेपदपक्षे समीचयते समीचयेते समीचयन्ते समीचयसे समीचयेथे समीचयध्वे समीचये समीचयावहे समीचयामहे। ततः लिटि परस्मैपदपक्षे समीचयाञ्चकार समीचयाञ्चकृतुः समीचयाञ्चक्रुः समीचयाञ्चकर्थ समीचयाञ्चक्रतुः समीचयाञ्चक्र समीचयाञ्चकार समीचयाञ्चकर समीचयाञ्चकृव समीचयाञ्चकृम। बहुलिटि समीचयां बभूव समीचयां बभूवतुः समीचयां बभूवुः समीचयां बभूविथ समीचयां बभूवथुः समीचयां बभूव समीचयां बभूव समीचयां बभूविव समीचयां बभूविम। असिलिटि समीचयामास समीचयामासतुः समीचयामासुः समीचयामासिथ समीचयामासथुः समीचयामास समीचयामास समीचयामासिव समीचयामासिम। ततः लुटि परस्मैपदपक्षे समीचयिता समीचयितारौ समीचयितारः समीचयितासि समीचयितास्थः समीचयितास्थ समीचयितास्मि समीचयितास्वः समीचयितास्मः आत्मनेपदपक्षे समीचयिता समीचयितारौ समीचयितारः समीचयितासे समीचयितासाथे समीचयिताद्भे
समीचयिता है, समीचयिता स्व है, समीचयिता स्म है। लृटि परस्मैपदपक्षे समीचयिष्यति, समीचयिष्यतः, समीचयिष्यन्ति, समीचयिष्यसि, समीचयिष्यथः, समीचयिष्यथ, समीचयिष्यामि, समीचयिष्यावः, समीचयिष्यामः। आत्मनेपदपक्षे समीचयिष्यते, समीचयिष्येते, समीचयिष्यन्ते, समीचयिष्यसे, समीचयिष्येथे, समीचयिष्यद्वे, समीचयिष्ये, समीचयिष्यावहे, समीचयिष्यामहे। लोटि परस्मैपदपक्षे समीचयतु, समीचयतात्, समीचयतां, समीचयन्तु, समीचय, समीचयतात्, समीचयतं, समीचयत, समीचयानि, समीचयाव, समीचयाम। आत्मनेपदपक्षे समीचयतां, समीचयेतां, समीचयन्तां, समीचयस्व, समीचयेथां, समीचयध्वं, समीचयै, समीचयावहै, समीचयामहै। ततः लङि सम्यचयत्, सम्यचयतां, सम्यचयन्, सम्यचयः, सम्यचयतं, सम्यचयत, सम्यचयं, सम्यचयाव, सम्यचयाम। आत्मनेपदपक्षे सम्यचयता, सम्यचयेतां, सम्यचयन्त, सम्यचयथाः, सम्यचयेथां, सम्यचयध्वं, सम्यचये, सम्यचयावहै, सम्यचयामहि। ततः विधिलिङ्गि परस्मैपदपक्षे समीचयेत्, समीचयेतां, समीचयेयुः, समीचयेः, समीचयेतं, समीचयेत, समीचयेयं, समीचयेव, समीचयेम। आत्मनेपदपक्षे समीचयेता, समीचयेयातां, समीचयेरन्, समीचयेथाः, समीचयेयाथां, समीचयेध्वं, समीचयेय, समीचयेवहि, समीचयेमहि। ततः आश्रितलिङ्गि परस्मैपदपक्षे समीच्यात्, समीच्यास्तां, समीच्यासुः, समीच्याः, समीच्यास्तं, समीच्यास्ता, समीच्यासं, समीच्यास्व, समीच्यास्म। आत्मनेपदपक्षे समीचयिषीष्ट, समीचयिषीयास्तां, समीचयिषीरन्, समीचयिषीष्ठाः, समीचयिषीयास्तां, समीचयिषीढ्वं, समीचयिषीय, समीचयिषीवहि, समीचयिषीमहि। इमानि अत्र रूपाणि भवन्ति। ततः लुङि उच्यते अग्रे सम्यचिचत् इति मूले। सम्यचिचत् इत्यपि अस्ति खलु, अन्यदपि अस्ति किं समी अचिचत् नाम तदेव शाकल्य तत्र इकोसवर्णे शाकल्यस्य ह्रस्वश्च इति पाक्षिकः प्रकृतिभावः अत्रापि चर्च्यमानः अस्ति। व्याख्यातरः कथयति सम्यचिचत् इति कथयति सस्य सम्यादेशस्य स्थानिवत्वेन उपसर्गत्वात् पृथक्करणं खलु। समीति आदेशः कृतश्चेदपि स्थानिवत्वेन उपसर्गधर्मः तस्मिन् अस्ति एव, अतः पृथक्करणं क्रियते। कथम् उपसर्गसमानाकारकं पूर्वपदं पृथक् क्रियते इति खलु उच्यते। पृथक्करणेन उत्तरपदपरत्वाभावे अपि अन्तरङ्गत्वात् जातः सम्यादेशो न प्रवर्तते इति अस्ति खलु। पृथक्करणेन उत्तरपदपरत्वाभावे अपि नाम उत्तरपदपरत्वं न भवति इति कृत्वा अपि अन्तरङ्गत्वात् जातः सम्यादेशः न निवर्तते। नाम सम्यादेशस्तु तिष्ठति एव, तस्य निवृत्तिः न भवति इति भावः। अतः एवं रूपद्वयं भवति। आदौ प्रकृतिभावाभावपक्षे वदामः सम्यचिचत्, सम्यचिचतां, सम्यचिचन्, सम्यचिचः, सम्यचिचतं, सम्यचिचत, सम्यचिचं, सम्यचिचाव, सम्यचिचाम। समीचीनम्। ततः आत्मनेपदपक्षे एवं सम्यचिचता, सम्यचिचयेतां, सम्यचिचन्त, सम्यचिचथाः, सम्यचिचेथां, सम्यचिचध्वं, सम्यचिचे, सम्यचिचावहि, सम्यचिचामहि। ततः प्रकृतिभावपक्षेऽपि रूपं दत्तमस्ति खलु मूले किं समी अचिचत्। अतः तत्पक्षेऽपि रूपाणि वदामि। समी अचिचत्, समी अचिचतां, समी अचिचन्, समी अचिचः, समी अचिचतं, समी अचिचत, समी अचिचं, समी अचिचाव, समी अचिचाम। आत्मनेपदपक्षे समी अचिचत्ता, समी अचिचत्,
समी अचिचेतां समी अचिचन्त समी अचिचथाः समी अचिचेथां समी अचिचद्ध्वम् समी अचिचे समी अचिचावहि समी अचिचामहि। एवं पक्षरूपाणि भवन्ति। इदानीं लृङि रूपाणि वदामः। लृङि परस्मैपदपक्षे सम्यचि एवं नैव एतावता अस्माभिः रूपाणि लुङि खलु उक्तानि। सत्यं लृङि एव रूपाणि अवशिष्टानि भवन्ति। तत्र परस्मैपदपक्षे सम्यचयिष्यत् सम्यचयिष्यतां सम्यचयिष्यन् सम्यचयिष्यः सम्यचयिष्यतं सम्यचयिष्यत सम्यचयिष्यं सम्यचयिष्याव सम्यचयिष्यामः। आत्मनेपदपक्षे सम्यचयिष्यत सम्यचयिष्येतां सम्यचयिष्यन्त सम्यचयिष्यथाः सम्यचयिष्येथां सम्यचयिष्यध्वम् सम्यचयिष्ये सम्यचयिष्यावहि सम्यचयिष्यामहि इति च आत्मनेपदपक्षे अत्र रूपाणि भवन्ति। अग्रे उच्यते तिर्यञ्चम् आचष्टे तिराययति। मूले पश्यन्तु। व्याख्याता कथयति तिरस् इत्यव्ययं पूर्वं पठितं खलु। अतः तिरस् इति अव्ययपूर्वात् तदेव कथयति व्याख्याता। तत्पूर्वात् अञ्चेः क्विनि ऋत्युः तद्दिग्रस्सः दीर्घोणिगञ्च इत्यनेन एवं खलु। अग्रे कथयति अञ्चेः क्विनि नलोपये तिरस् अच् इत्यस्मात् रणौ टिलोपेन धातोः निवृत्तौ एवं खलु। अच् इति टिभूतः सर्वोऽपि गच्छति। तिरसस्तिर्यलोपे इति तिरिभावेन तिरि इति आदेशः तिरस् इत्येतस्य स्थाने। इकारस्य वृद्धौ आयादेशे तिरायि तिरि णि तिरि इ तिरै इ आय तिराय इ तिरायि इत्यस्मात् ण्यन्तात् लडादीति भावः एवं खलु। अग्रे किं कथयति न च तिरसः पृथक्करणे सति धातोः प्रकृत्यैकाचेति प्रकृतिभावात् कथं टिलोपः इति वाच्यम्। तिरसित्यस्य कदापि अनुपसर्गतया उपसर्गसमानाकारत्वाभावेन पृथक्करणाभावात् इत्युच्यते। अस्य पृथक्करणं कर्तुं न शक्यते। नायम् उपसर्गः इति भावः। अस्तु तर्हि तिरायि इति यः धातुः अत्र सिद्धः अस्य रूपाणि वदामः। तत्र लटि परस्मैपदपक्षे तिराययति एवं खलु। लिटिति पिष्यपि गुणे अयादेशे च एवमत्र रूपाणि ज्ञेयानि। अग्रे विशेषः यः उच्यमानः वर्तते सः अग्रिमान् विशेषान् अपि द्रक्ष्यामः। तत्र लुङि विशेषः वक्ष्यते अग्रे इति चिन्तयामः। अस्तु लुङि अस्ति वा न वा इति पश्यामः एकवारं। रूपाणि पश्चादेव वदामः। कथयति नन्वेवं सति अञ्चते टिलोपेन अपहारे सति एवं खलु। अञ्चति परकत्वविरहात् कथमिह तिरसस्तिरिभावः इत्यतः आह अञ्चतेष्टिलोपेन मूले अञ्चेष्टिलोपेन अपहारेऽपि बहिरङ्गत्वेन असिद्धत्वात् तिरसस्तिरिः बहिरङ्गत्वेन कथयति बहिर्भूतणि निमित्तकत्वादिति भावः इति। अतः तिरि इति आदेशः भवत्येव इति भावः। कथयति ननु तिरसः तिरिः तत्र रेफाद् इकारस्य टेः इति लोपः स्यात् इत्याशङ्क्याः असिद्धवदत्राभावात्। कथयति असिद्धवदत्राभावात् इति चिणः लुङ्न्यायेन प्रथमटिलोपः असिद्धः। व्याख्याता कथयति प्रथमटिलोपः असिद्धः इत्यन्वयः।
दर्शयति, स्थितिं दर्शयति। तिरस् अच् इ इति स्थिते प्रथमप्रवृत्तः अच् इत्येवं टेर्लोपः तिरेः टिलोपे कर्तव्ये आभिहीयत्वात् असिद्धः इत्यर्थः। कथयति ननु प्रथमटिलोपस्य कथं तिरेष्टिलोपे कर्तव्ये असिद्धत्वम्? टिलोपशास्त्रस्य एकत्वात् इत्यतः। नाम टिलोपशास्त्रं तु एकमेव भवति खलु। कथयति चिणो लुङ्न्यायेन इति कथयति, बोधयति। चिणो लुङ्न्यायेन प्रथमटिलोपः असिद्धः इति। नाम चिणः लुङ्न्यायः कः इति कथयति। पचधातोः भावकर्मणोः लुङः तङि प्रथमपुरुषस्य एकवचने तशब्दे परे चिणभावकर्मणोः इति चिलेश्चिणि उपधः वृद्धौ आटि अपाचि इति उपधः वृद्धौ अटि अटि अपाचि इति अपाचि त इत्यस्मात् तिङश्च इति तरपि एवं खलु। अपाचि त तरप् तदन्तात् किमे तिङं व्ययघातामवद्रव्यप्रकर्षति आम् प्रत्यये अपाचितराम् एवं खलु। त अपाचि त इति तु लुप्तः भवति, नाम चिणो लुक् इति भवति तत्र। कथयति अपाचितराम् इति स्थिते चिणो लुक् इति प्रथमस्य तशब्दस्य लुकि कृते एवम् अपाचि ततराम् इति खलु जायते स्थितिः यतोहि त तत्र अस्ति एव। तदन्तात् तरपुक्तः, तदनन्तात् आम् इत्युक्तम्, अतः अपाचि ततराम् इति वक्तव्यम् वस्तुतः अत्र। कथयति चिणो लुक् इति प्रथमस्य तशब्दस्य लुकि कृते पुनः तरप् प्रत्ययतशब्दस्य लुङ् न भवति एवं खलु। कुतः? स्थानिभेदेन लुको भेदमाश्रित्य प्रथमलुकः असिद्धत्वेन व्यवधानात् इति स्थितिः। एवम् इहापि इत्यर्थः। नाम यथा तत्र तद्वद् अत्रापि इति भावः। अयं चिणः लुङ्न्यायः वर्तते, अत्र स्पष्टीकर्तव्यः अथवा अवगन्तव्यः सम्यक्तया, कदाचित् अग्रे अपेक्षा स्यात्। अतः प्रथमटिलोपः असिद्धः भवति। तदेव कथयति अत इति प्रथमटिलोपस्य असिद्धत्वादित्यर्थः। कथयति अतः पुनश्टिलोपो न, नाम पुनः टिलोपः न भवति इति भावः। अङ्गवृत्तपरिभाषया वा अपरः उपायः अपि उच्यमानः अस्ति। अङ्गवृत्तपरिभाषया वेति कथयति पुनश्टिलोपो न इति अनुषिज्यते। कथयति न च तिरेः इकारस्य अङ्गवृत्तपरिभाषया टेः इति लोपाभावे तिराययतीति वृद्धिरपि तस्य न स्यात् इति वाच्यम्। अङ्गवृत्तपरिभाषायाः अनित्यत्वेन वृद्धिविषये तदप्रवृत्तेः तस्य अप्रवृत्तेः, नाम वृद्धिविषये एषा परिभाषा न प्रवर्तते इति भावः इति तिरायि इति धातोः विशेषः उच्यते। अग्रे लङि विशेषः वक्ष्यते। ततः लङि वा अथवा किमुच्यते पश्यामः। अग्लोपित्वादिति मूले पश्यामः। चङि आमां सत्यं चङि चङ् नाम लुङः एव कश्चन विशेषः भवति। अतः तद् लुङि एव द्रक्ष्यामः। आदौ अत्र रूपाणि वदामः। तत्र लटिपरस्मैपदपक्षे तिराययति तिराययतः तिराययन्ति, तिराययसि तिराययथः तिराययथ, तिराययामि तिराययावः तिराययामः। आत्मनेपदपक्षे तिराययते तिराययेते तिराययन्ते, तिराययसे तिराययेथे तिराययध्वे, तिरायये तिराययावहे तिराययामहे। लिटिपरस्मैपदपक्षे तिराययाञ्चकार तिराययाञ्चक्रतुः तिराययाञ्चक्रुः, तिराययाञ्चकर्थः तिराययाञ्चक्रतुः तिराययाञ्चक्र, तिराययाञ्चकार तिराययाञ्चकर तिराययाञ्चकृव तिराययाञ्चकृम। बहुलिटि तिराययां बभूव तिराययां बभूवतुः तिराययां बभूवुः, तिराययां बभूविथ तिराययां बभूवथुः तिराययां बभूव, तिराययां बभूव तिराययां बभूविव तिराययां बभूविम। असिरिटि
तिराययामास तिराययामासतुः तिराययामासुः तिराययामासिथ तिराययामासथुः तिराययामास तिराययामास तिराययामासिव तिराययामासिमः। समीचीनम्। ततः लुटि परस्मैपदपक्षे तिराययिता तिराययितारौ तिराययितारः तिराययितासि तिराययितास्थः तिराययितास्थ तिराययितास्मि तिराययितास्वः तिराययितास्मः। आत्मनेपदपक्षे तिराययितासे तिराययिता तिराययितारौ तिराययितारः तिराययितासे तिराययितासाथे तिराययिताद्वे तिराययिताहे तिराययितास्वहे तिराययितास्महे। ततः लृटि परस्मैपदपक्षे तिराययिष्यति तिराययिष्यतः तिराययिष्यन्ति तिराययिष्यसि तिराययिष्यथः तिराययिष्यथ तिराययिष्यामि तिराययिष्यावः तिराययिष्यामः। आत्मनेपदपक्षे तिराययिष्यते तिराययिष्येते तिराययिष्यन्ते तिराययिष्यसे तिराययिष्येथे तिराययिष्यद्वे तिराययिष्ये तिराययिष्यावहे तिराययिष्यामहे। लोटि परस्मैपदपक्षे तिराययतु तिराययतात् तिराययतां तिराययन्तु तिराययतं तिराययतात् तिराययतं तिराययत तिराययं तिराययाव तिराययाम। ततः आत्मनेपदपक्षे तिराययतां तिराययेतां तिराययन्तां तिराययस्व तिराययेथां तिराययध्वं तिरायये तिराययावहि तिराययामहि। तथा लुङि परस्मैपदपक्षे नैव लङि परस्मैपदपक्षे तत्र आम् अतिराययत् अतिराययताम् अतिराययन् अतिराययः अतिराययतम् अतिराययत अतिराययम् अतिराययाव अतिराययाम। आत्मनेपदपक्षे अतिराययत अतिराययेताम् अतिराययन्त अतिराययथाः अतिराययेथाम् अतिराययध्वम् अतिरायये अतिराययावहि अतिराययामहि। ततः विधिनीय परस्मैपदपक्षे तिराययेत् तिराययेतां तिराययेयुः तिराययेः तिराययेतं तिराययेत तिराययेयं तिराययेव तिराययेम। आत्मनेपदपक्षे तिराययेत तिराययेयातां तिराययेरन् तिराययेथाः तिराययेयाथां तिराययेध्वम् तिराययेय तिराययेवहि तिराययेमहि। ततः आशीलिङ्गि परस्मैपदपक्षे तिराय्यात् तिराय्यास्तां तिराय्यासुः तिराय्याः तिराय्यास्तं तिराय्यास्त तिराय्यासं तिराय्यास्व तिराय्यास्म। आत्मनेपदपक्षे तिराययिषीष्ट तिराययिषीयास्तां तिराययिषीरन् तिराययिषीष्ठाः तिराययिषीयास्थां तिराययिषीध्वम् तिराययिषीय तिराययिषीवहि तिराययिषीमहि। ततः लुङि रूपाणि वदामः। लुङि विशेषः उच्यमानः अस्ति व्याख्यातः अग्लोपित्वात् मूले उक्तं खलु चङि अग्लोपित्वात् उपधः ह्रस्वो न इति एवं खलु अणुचङ्ग्युपधायाः ह्रस्वः तत्र इति न भवति। कुतः? यतोहि अग्लोपित्वम् अस्य धातोः भवति इति कृत्वा कथयति तिरस् अच् इति स्थिते टेः इति अचो धातोः लोपे सति तिरि इत्यस्य अग्लोपित्वम् अचो धातोर्लोपे अकारस्यापि लोपसत्वात् इत्यभिमानः। एवं रीत्या अत्र अभिमानः नाम एवं रीत्या अत्र चिन्तनम् अथवा एवं रीत्या अत्र मन्यते इति भावः इति अभिमन्यते इति भावः एवं खलु। अतः अतितिरायत् इति रूपं भवति इति भावः। तत्र रूपाणि वदामः। अतितिरायत् अतितिरायताम् अतितिरायन् अतितिरायः अतितिरायतम् अतितिरायत अतितिरायम् अतितिरायाव अतितिरायाम। आत्मनेपदपक्षे
अतिथिरायत अतिथिरायेताम् अतिथिरायन्त अतिथिरायथाः अतिथिरायेथाम् अतिथिरायध्वम् अतिथिराये अतिथिरायावहि अतिथिरायामहि। ततः अपि च अत्र लुङि नाम अणुचङ्गिपदः ह्रस्वः इति उपतः ह्रस्वः न भवति कुतः नाग्लोपिशः सुहृदिताम् इति भावः, तदपि स्मर्तव्यम्। अस्तु, तत्पठितमस्ति पूर्वम्। अस्तु, लृङि परस्मैपदपक्षे अतिराययिष्यत् अतिराययिष्यताम् अतिराययिष्यन् अतिराययिष्यः अतिराययिष्यतम् अतिराययिष्यत अतिराययिष्यम् अतिराययिष्याव अतिराययिष्याम। आत्मनेपदपक्षे अतिराययिष्यत अतिराययिष्येताम् अतिराययिष्यन्त अतिराययिष्यथाः अतिराययिष्येथाम् अतिराययिष्यध्वम् अतिराययिष्ये अतिराययिष्यावहि अतिराययिष्यामहि इति अत्र इमानि रूपाणि भवन्ति। अग्रे पश्यामः किम् अस्ति। कथयति सध्राययति, मूले उक्तं खलु सध्रिञ्चमाचष्टे सध्राययति, अयमपि शब्दः अस्माभिः सध्रिच शब्दः पूर्वं शब्दाधिकारे पठितः, सध्रिं सध्रिञ्चौ सध्रिञ्च इत्यादीनि रूपाणि। तर्हि प्रकृते सध्रिञ्चम् आचष्टे इत्येतस्मिन् अर्थे तत्र वस्तुतः सः इति उपपदपूर्वकः अञ्च इति धातुः भवति। अञ्च धातोः नकारस्य लोपः भवति। सः अच् इ इत्यवस्थायां व्याख्याता कथयति सहस्य सध्रिः, एवं खलु। ततः सः नैव सध्रि अच् इ इति स्थितिः जायते खलु। तत्र नाम नैव सः स्थाने सध्रि इति जायते खलु, सध्रि अच् इ इति भवेत् खलु। आम्, सहस्य सध्रि इति सूत्रमेव अस्ति, षष्ठं सूत्रम् अस्माभिः पूर्वं पठितं, भवन्तः स्मरेयुः सध्रिं शब्दनिरूपणावसरे, एवं खलु। तर्हि अग्रे कथयति तिरायतीति वद्रूपम् इति। अच् इत्येतस्य लोपः भवति, टिलोपत्वात् सर्वलोपः जायते, सध्रि इ इति स्थितिः जायते। तत्र सध्रि इ इत्यवस्थायाम् अचोन्यणिति भवति, सध्रै इ आयादेशः सध्राय इ सध्रायि इति नामधातुः सिद्धः भवति। व्याख्याता कथयति सः इत्येतस्य उपसर्गत्वाभावान् न पृथक्करणं तदाह अससध्रायदिति, तत्तु लुङि उच्यमानम् अस्ति, एवं खलु। अतः लुङः पूर्वं यानि रूपाणि अत्र यानि रूपाणि भवन्ति तानि रूपाणि आदौ वदामः। तत्र लटि परस्मैपदपक्षे सध्राययति सध्राययतः सध्राययन्ति सध्राययसि सध्राययथः सध्राययथ सध्राययामि सध्राययावः सध्राययामः। आत्मनेपदपक्षे सध्राययते सध्राययेते सध्राययन्ते सध्राययसे सध्राययेथे सध्राययध्वे सध्रायये सध्राययावहे सध्राययामहे। ततः लिटि परस्मैपदपक्षे सध्राययाञ्चकार सध्राययाञ्चक्रतुः सध्राययाञ्चक्रुः सध्राययाञ्चकर्थ सध्राययाञ्चक्रतुः सध्राययाञ्चक्र सध्राययाञ्चकार सध्राययाञ्चकर सध्राययाञ्चकृव सध्राययाञ्चकृम। असिलिटि नैव भुविलिटि सध्राययां बभूव सध्राययां बभूवतुः सध्राययां बभूवुः सध्राययां बभूविथ सध्राययां बभूवतुः सध्राययां बभूव सध्राययां बभूव सध्राययां बभूविव सध्राययां बभूविम। असिलिटि सध्राययामास सध्राययामासतुः सध्राययामासुः
सद्ध्राययामासिथ सद्ध्राययामासथुः सद्ध्राययामास सद्ध्राययामासा सद्ध्राययामासिव सद्ध्राययामासिम एवं किल। ततः आत्मनेपदपक्षे वदामः। सद्ध्राययाञ्चक्रे सद्ध्राययाञ्चक्राते सद्ध्राययाञ्चक्रिरे सद्ध्राययाञ्चक्रिषे सद्ध्राययाञ्चक्राथे सद्ध्राययाञ्चक्रिड्वे सद्ध्राययाञ्चक्रे सद्ध्राययाञ्चक्रिवहे सद्ध्राययाञ्चक्रिमहे। ततः लुटि परस्मैपदपक्षे सद्ध्राययिता सद्ध्राययितारौ सद्ध्राययितारः सद्ध्राययितासि सद्ध्राययितास्थः सद्ध्राययितास्थ सद्ध्राययितास्मि सद्ध्राययितास्वः सद्ध्राययितास्मः। आत्मनेपदपक्षे सद्ध्राययिता सद्ध्राययितारौ सद्ध्राययितारः सद्ध्राययितासे सद्ध्राययितासाथे सद्ध्राययिताध्वे सद्ध्राययिताहे सद्ध्राययितास्वहे सद्ध्राययितास्महे। ततः लृटि परस्मैपदपक्षे सद्ध्राययिष्यति सद्ध्राययिष्यतः सद्ध्राययिष्यन्ति सद्ध्राययिष्यसि सद्ध्राययिष्यथः सद्ध्राययिष्यथ सद्ध्राययिष्यामि सद्ध्राययिष्यावः सद्ध्राययिष्यामः। आत्मनेपदपक्षे सद्ध्राययिष्यते सद्ध्राययिष्येते सद्ध्राययिष्यन्ते सद्ध्राययिष्यसे सद्ध्राययिष्येथे सद्ध्राययिष्यद्वे सद्ध्राययिष्ये सद्ध्राययिष्यावहे सद्ध्राययिष्यामहे। लोटि परस्मैपदपक्षे सद्ध्राययतु सद्ध्राययतात् सद्ध्राययतां सद्ध्राययन्तु सद्ध्रायय सद्ध्राययतात् सद्ध्राययतं सद्ध्राययत सद्ध्राययानि सद्ध्राययाव सद्ध्राययाम। आत्मनेपदपक्षे सद्ध्राययतां सद्ध्राययेतां सद्ध्राययन्तां सद्ध्राययस्व सद्ध्राययेथां सद्ध्राययध्वं सद्ध्राययै सद्ध्राययावहै सद्ध्राययामहै। ततः लङि परस्मैपदपक्षे असद्ध्राययत् असद्ध्राययताम् असद्ध्राययन् असद्ध्राययः असद्ध्राययतम् असद्ध्राययत असद्ध्राययम् असद्ध्राययाव असद्ध्राययाम। आत्मनेपदपक्षे असद्ध्राययता असद्ध्राययेताम् असद्ध्राययन्त असद्ध्राययथाः असद्ध्राययेथाम् असद्ध्राययध्वम् असद्ध्रायये असद्ध्राययावहि असद्ध्राययामहि। विधिलिङ्गि परस्मैपदपक्षे सद्ध्राययेत् सद्ध्राययेतां सद्ध्राययेयुः सद्ध्राययेः सद्ध्राययेतं सद्ध्राययेत सद्ध्राययेयं सद्ध्राययेव सद्ध्राययेम। आत्मनेपदपक्षे सद्ध्राययेता सद्ध्राययेयातां सद्ध्राययेरन् सद्ध्राययेः सद्ध्राययेयाथां सद्ध्राययेध्वम् सद्ध्राययेय सद्ध्राययेवहि सद्ध्राययेमहि। आशीलिङ्गि परस्मैपदपक्षे सद्ध्राय्यात् सद्ध्राय्यास्तां सद्ध्राय्यासुः सद्ध्राय्याः सद्ध्राय्यास्तं सद्ध्राय्यास्त सद्ध्राय्यासं सद्ध्राय्यास्व सद्ध्राय्यास्म। आत्मनेपदपक्षे सद्ध्राययिषीष्ट सद्ध्राययिषीयास्तां सद्ध्राययिषीरन् सद्ध्राययिषीष्ठाः सद्ध्राययिषीयास्थां सद्ध्राययिषीढ्वम् सद्ध्राययिषीय सद्ध्राययिषीवहि सद्ध्राययिषीमहि। तदेव लुङि उक्तवान् खलु सहेत्यस्य उपसर्गत्वाभावान्न पृथक्करणं ददाह अससद्ध्रायदिति मूले अससद्ध्रायत् रूपाणि वदामः। अससद्ध्रायत् अससद्ध्रायताम् अससद्ध्रायन् अससद्ध्रायः अससद्ध्रायतम् अससद्ध्रायत अससद्ध्रायम् अससद्ध्रायाव अससद्ध्रायाम। आत्मनेपदपक्षे अससद्ध्रायता अससद्ध्रायेताम् अससद्ध्रायन्त अससद्ध्रायथाः अससद्ध्रायेथाम् अससद्ध्रायध्वम् अससद्ध्राये अससद्ध्रायावहि अससद्ध्रायामहि। लृङि परस्मैपदपक्षे असद्ध्राययिष्यत् असद्ध्राययिष्यताम् असद्ध्राययिष्यन् असद्ध्राययिष्यः असद्ध्राययिष्यतम् असद्ध्राययिष्यत असद्ध्राययिष्यः असद्ध्राययिष्यम् पुनः वदामि मध्यमपुरुषे
असद्ध्राययिष्यः असद्ध्राययिष्यतम् असद्ध्राययिष्यत उत्तमपुरुषे असद्ध्राययिष्यम् असद्ध्राययिष्याव असद्ध्राययिष्याम आत्मनेपदपक्षे असद्ध्राययिष्यत असद्ध्राययिष्येताम् असद्ध्राययिष्यन्त असद्ध्राययिष्यथाः असद्ध्राययिष्येथाम् असद्ध्राययिष्यध्वम् असद्ध्राययिष्ये असद्ध्राययिष्यावहि असद्ध्राययिष्यामहि इमानि रूपाणि भवन्ति। समीचीनम्। अग्रे उच्यते विश्वद्र्यञ्चमिति मूले कथयति विश्वद्र्यञ्चम् अविविश्वद्रायत् साक्षात् लुङि एव कथयन्नस्ति एषः खलु। वस्तुतः विश्वद्र्यञ्चम् आचष्टे विश्वद्राययति इति लटि नाम लटि सामान्यः एव विशेषः तत् साक्षात् लुङि एव मूले ग्रन्थकारः कथयन्नस्ति। सूत्रं पठितमस्ति खलु अस्माभिः पूर्वं विश्वग्देवयोश्चटेरद्रञ्चतावप्रत्यये तदेव कथयति व्याख्याता विश्वक् अच् इ नाम विश्वक् उपपदे सति अञ्चु धातोः णिचि अञ्चोः अञ्च धातोः णलोपे विश्वक् अच् इ इति स्थिते विश्वग्देवयोश्चटेरद्रञ्चतावप्रत्यये इति विश्वक् शब्दटेरद्र्यादेशे विश्वक् शब्दटेः न विश्वक् शब्दटेः विश्वक् शब्दस्य यः टी भागः वर्तते तस्य अद्र्यादेशे का स्थितिः जायते विश्वक् इत्यत्र टी भागः कः अक् तस्य स्थाने अद्रि आदेशः तर्हि विश्वद्रि एवं खलु विश्वद्रि अच् इ इति जातम् अग्रे टेः इत्यचः धातोर्लोपे विश्वद्रि इ इति स्थिते वृद्धौ आयादेशे विश्वद्रायि इति णिन्ताल्लिटि णिन्ताल्लटि विश्वद्राययतीति रूपम् एवं खलु। परन्तु मूले तु लुङः रूपं प्रदत्तं वर्तते तदपि पश्यामः। आदौ क्रमशः अत्र रूपाणि वयं वदामः। तत्र आदौ लटि नाम तर्हि णन्तः नाम धातुः कः अत्र सिद्धः विश्वद्रायि तस्य रूपाणि वक्तव्यानि सन्ति। तत्र लटि परस्मैपदपक्षे विश्वद्राययति विश्वद्राययतः विश्वद्राययन्ति विश्वद्राययसि विश्वद्राययथः विश्वद्राययथ विश्वद्राययामि विश्वद्राययावः विश्वद्राययामः आत्मनेपदपक्षे विश्वद्राययस्ते विश्वद्राययेते विश्वद्राययन्ते विश्वद्राययसे विश्वद्राययेथे विश्वद्राययध्वे विश्वद्रायये विश्वद्राययावहे विश्वद्राययामहे। ततः लिटि परस्मैपदपक्षे विश्वद्राययाञ्चकार विश्वद्राययाञ्चक्रतुः विश्वद्राययाञ्चक्रुः विश्वद्राययाञ्चकर्थ विश्वद्राययाञ्चक्रतुः विश्वद्राययाञ्चक्र विश्वद्राययाञ्चकार विश्वद्राययाञ्चक्र विश्वद्राययाञ्चकृभ विश्वद्राययाञ्चकृम। ततः भुविलिटि विश्वद्राययां बभूव विश्वद्राययां बभूवतुः विश्वद्राययां बभूवुः विश्वद्राययां बहुविध विश्वद्राययां बभूवतुः विश्वद्राययां बभूव विश्वद्राययां बभूव विश्वद्राययां बभूविव विश्वद्राययां बभूविम। असिरिटि विश्वद्राययामास विश्वद्राययामासतुः विश्वद्राययामासुः विश्वद्राययामासिथ विश्वद्राययामासथुः विश्वद्राययामास विश्वद्राययामास विश्वद्राययामासिव विश्वद्राययामासिम। आत्मनेपदपक्षे विश्वद्राययाञ्चक्रे विश्वद्राययाञ्चक्राते विश्वद्राययाञ्चक्रिरे विश्वद्राययाञ्चक्रुषे विश्वद्राययाञ्चक्राथे विश्वद्राययाञ्चक्रिड्वे विश्वद्राययाञ्चक्रे विश्वद्राययाञ्चक्रिबहे विश्वद्राययाञ्चक्रिमहे। ततः लुटि परस्मैपदपक्षे विश्वद्राययिता विश्वद्राययितारौ विश्वद्राययितारः विश्वद्राययितासि विश्वद्राययितास्थः विश्वद्राययितास्थ
विश्वद्राययितास्मि विश्वद्राययितास्वः विश्वद्राययितास्मः आत्मनेपदपक्षे विश्वद्राययिता विश्वद्राययितारौ विश्वद्राययितारः विश्वद्राययितासे विश्वद्राययितासाथे विश्वद्राययिताद्वे विश्वद्राययिताहे विश्वद्राययितास्वहे विश्वद्राययितास्महे ततः लृटि परस्मैपदपक्षे विश्वद्राययिष्यति विश्वद्राययिष्यतः विश्वद्राययिष्यन्ति विश्वद्राययिष्यसि विश्वद्राययिष्यथः विश्वद्राययिष्यथः विश्वद्राययिष्यामि विश्वद्राययिष्यावः विश्वद्राययिष्यामः आत्मनेपदपक्षे विश्वद्राययिष्यते विश्वद्राययिष्येते विश्वद्राययिष्यन्ते विश्वद्राययिष्यसे विश्वद्राययिष्येथे विश्वद्राययिष्यद्वे विश्वद्राययिष्ये विश्वद्राययिष्यावहे विश्वद्राययिष्यामहे ततः लोटि परस्मैपदपक्षे विश्वद्राययतु विश्वद्राययतात् विश्वद्राययतां विश्वद्राययन्तु विश्वद्रायय विश्वद्राययतं विश्वद्राययतात् विश्वद्रायय विश्वद्राययतात् विश्वद्राययतं विश्वद्राययत विश्वद्राययानि विश्वद्राययाव विश्वद्राययाम आत्मनेपदपक्षे विश्वद्राययतां विश्वद्राययेतां विश्वद्राययन्तां विश्वद्राययस्व विश्वद्राययेथां विश्वद्राययध्वं विश्वद्राययै विश्वद्राययावहै विश्वद्राययामहै ततः लङि परस्मैपदपक्षे अविश्वद्राययत् अविश्वद्राययताम् अविश्वद्राययः अविश्वद्राययतम् अविश्वद्राययत अविश्वद्रायया नैव अविश्वद्रायये अविश्वद्राययम् अविश्वद्राययाव अविश्वद्राययाम एवम् उत्तमपुरुषः आत्मनेपदपक्षे अविश्वद्राययत अविश्वद्राययेताम् अविश्वद्राययन्त अविश्वद्राययथाः अविश्वद्राययेथाम् अविश्वद्राययध्वम् अविश्वद्रायये अविश्वद्राययावहि अविश्वद्राययामहि ततः विधिनी परस्मैपदपक्षे विश्वद्राययेत् विश्वद्राययेतां विश्वद्राययेयुः विश्वद्राययेः विश्वद्राययेतं विश्वद्राययेत विश्वद्राययेयं विश्वद्राययेव विश्वद्राययेम आत्मनेपदपक्षे विश्वद्राययेत विश्वद्राययेयातां विश्वद्राययेरन् विश्वद्राययेत्थाः विश्वद्राययेयाथां विश्वद्राययेध्वम् विश्वद्राययेय विश्वद्राययेवहि विश्वद्राययेमहि ततः लुङि परस्मैपदपक्षे विश्वद्राय्यात् विश्वद्राय्यास्तां विश्वद्राय्यासुः विश्वद्राय्याः विश्वद्राय्यास्तं विश्वद्राय्यास्ता विश्वद्राय्यासं विश्वद्राय्यास्व विश्वद्राय्यास्म आत्मनेपदपक्षे विश्वद्राययिषीष्ट विश्वद्राययिषीयास्तां विश्वद्राययिषीरन् विश्वद्राययिषीष्ठाः विश्वद्राययिषीयास्थां नैव पुनः वदामि विश्वद्राययिषीष्ट विश्वद्राययिषीयास्तां विश्वद्राययिषीरन् मध्यमपुरुषे विश्वद्राययिषीष्ठाः विश्वद्राययिषीयास्थां विश्वद्राययिषीढ्वम् विश्वद्राययिषीय विश्वद्राययिषीवहि विश्वद्राययिषीमहि ततः लुङि मूले दत्तमस्ति खलु रूपमेकम् अविविश्वद्रायत् रूपाणि वदामः अविविश्वद्रायत् अविविश्वद्रायताम् अविविश्वद्रायन् अविविश्वद्रायः अविविश्वद्रायतम् अविविश्वद्रायत अविविश्वद्रायम् अविविश्वद्रायाव अविविश्वद्रायम आत्मनेपदपक्षे अविविश्वद्रायत अविविश्वद्रायेताम् अविविश्वद्रायन्त अविविश्वद्रायथाः अविविश्वद्रायेथाम् अविविश्वद्रायध्वम् अविविश्वद्राये अविविश्वद्रायावहि अविविश्वद्रायामहि ततः लृङि परस्मैपदपक्षे अविश्वद्राययिष्यत् अविश्वद्राययिष्यताम् अविश्वद्राययिष्यत अविश्वद्राययिष्यः
अविश्वद्राययिष्यतम् अविश्वद्राययिष्यत अविश्वद्राययिष्यम् अविश्वद्राययिष्याव अविश्वद्राययिष्याम आत्मनेपदपक्षे अविश्वद्राययिष्यत अविश्वद्राययिष्येताम् अविश्वद्राययिष्यन्त अविश्वद्राययिष्यथाः अविश्वद्राययिष्येथाम् अविश्वद्राययिष्यध्वम् अविश्वद्राययिष्ये अविश्वद्राययिष्यावहि अविश्वद्राययिष्यामहि इति इमानि रूपाणि अत्र विश्वद्रायि इति नाम धातोः भवन्ति। अग्रे कथयति व्याख्यात देवद्र्यञ्चम् इति मूले अस्ति खलु देवद्र्यञ्चम् अधिदेवद्रायत् अत्रापि लुङः एव रूपं दत्तमस्ति। देवद्र्यञ्चम् अर्थात् देवद्र्यञ्चम् आचष्टे देवद्राययति इत्यादीनि रूपाणि अत्र साधनीयानि सन्ति। व्याख्याता कथयति देवशब्दस्य टेः अद्र्यादेशे केन तदेव सूत्रं किं विश्वदेवयोश्च टेरद्रञ्चतावत्प्रत्यये कथयति देवद्राययतीति सिद्धवत् कृत्य लुङ्याः नाम लुङि कथयन्नस्ति। अस्तु तर्हि अत्र देवद्रि नाम मूलतः तद् टेः अद्रि आदेशः भवति खलु देव इति शब्दस्य देव इत्यत्र टिभागः अकारः तस्य अद्रि आदेशः देवद्रि अच् इ पुनः टेः लोपे सति नाम अच् इत्येतस्य लोपे सति देवद्रि इ पुनः वृद्धिः देवद्रै इ पुनः आयादेशः देवद्रायि इति अत्र धातुः जायते अस्य लटि परस्मैपदपक्षे देवद्राययति देवद्राययतः देवद्राययन्ति देवद्राययसि देवद्राययथः देवद्राययथ देवद्राययामि देवद्राययावः देवद्राययामः आत्मनेपदपक्षे देवद्राययते देवद्राययेते देवद्राययन्ते देवद्राययसे देवद्राययेथे देवद्राययध्वे देवद्रायये देवद्राययावहे देवद्राययामहे लिटि परस्मैपदपक्षे तत्रापि क्री लिटि देवद्राययाञ्चकार देवद्राययाञ्चक्रतुः देवद्राययाञ्चक्रुः देवद्राययाञ्चकर्थ देवद्राययाञ्चक्रतुः देवद्राययाञ्चक्रुः देवद्राययाञ्चकार देवद्राययाञ्चक्र देवद्राययाञ्चक्रुः देवद्राययाञ्चक्रिम मध्यमपुरुषस्य बहुवचने देवद्राययाञ्चक्र इति। अस्तु भुविलिटि देवद्राययां बभूव देवद्राययां बभूवतुः देवद्राययां बभूवुः देवद्राययां बभूविथ देवद्राययां बभूवतुः देवद्राययां बभूव नैव बभूवथुः मध्यमद्विवचने बहुवचने देवद्राययां बभूव देवद्राययां बभूव देवद्राययां बभूविव देवद्राययां बभूविम असिलिटि देवद्राययामास देवद्राययामासतुः देवद्राययामासुः देवद्राययामासिथ देवद्राययामासतुः देवद्राययामास देवद्राययामास देवद्राययामासिव देवद्राययामासिम आत्मनेपदे देवद्राययाञ्चक्रे देवद्राययाञ्चक्राते देवद्राययाञ्चक्रिरे देवद्राययाञ्चकृषे देवद्राययाञ्चक्राथे देवद्राययाञ्चकृड्वे देवद्राययाञ्चक्रे देवद्राययाञ्चक्रिवहे देवद्राययाञ्चक्रिमहे ततः लुटि परस्मैपदपक्षे देवद्राययिता देवद्राययितारौ देवद्राययितारः देवद्राययितासि देवद्राययितास्थः देवद्राययितास्था देवद्राययितास्मि देवद्राययितास्वः देवद्राययितास्मः आत्मनेपदपक्षे देवद्राययिता देवद्राययितारौ देवद्राययितारः देवद्राययितासे देवद्राययितासाथे देवद्राययिताध्वे देवद्राययिताहे देवद्राययितास्वहे देवद्राययितास्महे ततः लृडि परस्मैपदपक्षे देवद्राययिष्यति देवद्राययिष्यतः देवद्राययिष्यन्ति देवद्राययिष्यसि देवद्राययिष्यथः देवद्राययिष्यथ देवद्राययिष्यामि देवद्राययिष्यावः देवद्राययिष्यामः आत्मनेपदपक्षे देवद्राययिष्यते देवद्राययिष्येते देवद्राययिष्यन्ते देवद्राययिष्यसे देवद्राययिष्येथे देवद्राययिष्यध्वे देवद्राययिष्ये देवद्राययिष्यावहे देवद्राययिष्यामहे ततः लोटि परस्मैपदपक्षे
देवद्राययतु देवद्राययतात् देवद्राययतां देवद्राययन्तु देवद्रायय देवद्राययतात् देवद्राययतं देवद्राययत देवद्राययानि देवद्राययाव देवद्राययाम आत्मनेपदपक्षे देवद्राययतां देवद्राययेतां देवद्राययन्तां देवद्राययस्व देवद्राययेतां देवद्राययध्वम् देवद्राययै देवद्राययावहै देवद्राययामहै ततः लङि परस्मैपदपक्षे अदेवद्राययत् अदेवद्राययताम् अदेवद्राययन्त अदेवद्राययथाः अदेवद्राययेथाम् अदेवद्राययध्वम् नैव लङि परस्मैपदपक्षे खलु उच्यमानानि सन्ति अदेवद्राययत् अदेवद्राययताम् अदेवद्राययन् अदेवद्राययः अदेवद्राययतम् अदेवद्राययत अदेवद्रायया अदेवद्राययम् अदेवद्राययाव अदेवद्राययाम आत्मनेपदपक्षे अदेवद्राययत अदेवद्राययेताम् अदेवद्राययन्त अदेवद्राययथाः अदेवद्राययेथाम् अदेवद्राययध्वम् अदेवद्रायये अदेवद्राययावहि अदेवद्राययामहि ततः विधिलिङ्गि परस्मैपदपक्षे देवद्रायये देवद्राययेतां देवद्राययेयुः देवद्राययेः देवद्राययेतं देवद्राययेत देवद्राययेयं देवद्राययेव देवद्राययेम आत्मनेपदपक्षे देवद्राययेत देवद्राययेयातां देवद्राययेरन् देवद्राययेथाः देवद्राययेयाथां देवद्राययेध्वम् देवद्राययेय देवद्राययेवहि देवद्राययेमहि ततः आशीर्लिङ्गि परस्मैपदपक्षे देवद्राय्यात् देवद्राय्यास्तां देवद्राय्यासुः देवद्राय्याः देवद्राय्यास्तं देवद्राय्यास्ता देवद्राय्यासं देवद्राय्यास्व देवद्राय्यास्म आत्मनेपदपक्षे देवद्राययिषीष्ट देवद्राययिषीयास्तां देवद्राययिषीरन् देवद्राययिषीष्ठाः देवद्राययिषीयास्थां देवद्राययिषीढ्वम् देवद्राययिषीय देवद्राययिषीवहि देवद्राययिषीमहि ततः लङि परस्मैपदपक्षे अधिदेवद्रायत् अधिदेवद्रायताम् अधिदेवद्रायन् अधिदेवद्रायः अधिदेवद्रायतम् अधिदेवद्रायत अधिदेवद्रायम् अधिदेवद्रायाव अधिदेवद्रायाम आत्मनेपदपक्षे अधिदेवद्रायत अधिदेवद्रायेताम् अधिदेवद्रायन्त अधिदेवद्रायथाः अधिदेवद्रायेथाम् अधिदेवद्रायध्वम् अधिदेवद्राये अधिदेवद्रायावहि अधिदेवद्रायामहि ततः लुङि सम्पन्नानि खलु अधुना तदेव मूले अपि एकं रूपं लुङि प्रदत्तमेव खलु अधिदेवद्रायत् तत्र व्याख्यात्रापि लुङ्याः इत्युक्तमेव खलु अस्तु अपि च उक्तम् अतितरायदिवद् रूपम् इति अस्तु लृङि वदामः परस्मैपदपक्षे तत्र अदेवद्राययिष्यत् अदेवद्राययिष्यत्ताम् अदेवद्राययिष्यन् अदेवद्राययिष्यः अदेवद्राययिष्यतम् अदेवद्राययिष्यत अदेवद्राययिष्यम् अदेवद्राययिष्याव अदेवद्राययिष्याम इति लृङि परस्मैपदपक्षे रूपाणि भवन्ति अधुना लृङि आत्मनेपदपक्षे रूपाणि वदामः अदेवद्राययिष्यत अदेवद्राययिष्येताम् अदेवद्राययिष्यन्त अदेवद्राययिष्यथाः अदेवद्राययिष्येथाम् अदेवद्राययिष्यध्वम् अदेवद्राययिष्ये अदेवद्राययिष्यावहि अदेवद्राययिष्यामहि इति इमानि रूपाणि देवद्रायि इत्यस्य धातोः लृङ् लकारे भवन्ति समीचीनम् अग्रे अदसपूर्वकस्य अञ्चधातोः विषये उच्यमानम् अस्ति सम्बन्धः विश्वग्देवयोश्च टेरद्रञ्चतावप्रत्यये इत्यनेन सह अपि अस्ति अतः तं विशेषं वयम् अग्रिमे पाठे पठिष्यामः अद्यतनपाठः तावत् अत्रैव उपसंह्रियते मङ्गलं कुर्मः श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हरदिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां
पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च दिङन्ते नामधातुप्रकरणस्यास्य अस्माकं क्रमे एषः तत्र त्रयोविंशतितमः पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।